शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः अनन्तस्य प्रमेयस्य नाम 12 अर्जुनाय पुरा गीतं गोपालेन महात्मना द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ अस्य श्रीकृष्ण दिव्य 12 नाम स्तोत्र महामन्त्रस्य फल्गुण ऋषिः अनुष्टुप् छन्दः परमात्मा देवता ॐ बीजं स्वाहायेति शक्तिः श्रीगोपालकृष्ण प्रीत्यर्थे जपे विनियोगः जानुभ्यामपि धावन्तं बाहुभ्यामति सुन्दरम् सकुण्डलालकं बालं गोपालं चिन्तयेदुषः प्रथमं तु हरिं वन्द्या द्वितीयं केशवं तथा तृतीयं पद्मनाभं च चतुर्थं वामनं तथा पञ्चमं वेदगर्भं तु षष्ठं च मधुसूदनम् सप्तमं वासुदेवं च वराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं तु जनार्दनम् कृष्णमेकादशं प्रोक्तं 12 श्रीधरं तथा एतानि 12 नामानि मया प्रोक्तानि फल्गुणा कालत्रयं पठेद्यस्तु तस्य पुण्यफलं शृणु चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलमाप्नोति मानवः।